च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च साम्याय च नमः उर्वयाय च खल्याय च नमो पन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुराय च सुराय च नमः सुराय भेदिने च नमो बिलमणि च कवचिने च नमो वर्मिले च वरुथिने च नमः सुताय च सुतसेनाय च नमो दुंदुभ्याय च न्याय च नमो निषट्टे गणे केस्तु धीमते च नमस्ते शेवे चायुधिने च नमः स्वायुधाय च सुधम्ने च नमः सुप्त्याय च अक्षाय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशंताय